ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ಕಾಶಿಪುರಾಧಿನಾಥ ಕಾಲಭೈರವ ದೇವರ ಮಂತ್ರವನ್ನು ಇಂದು ನಾವು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಇಂದು ಅಂದರೆ ಅಂತಿಮ ಧನುರ್ಮಾಸದ ಸೋಮವಾರ ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಅಷ್ಟಸಿದ್ಧಿ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಇಷ್ಟಾರ್ಥ ಸಿದ್ಧಿಯಾಗುತ್ತದೆ ಕಾರ್ಯಸಿದ್ಧಿಯಾಗುತ್ತದೆ ಮತ್ತು ದುಷ್ಟಶಕ್ತಿಗಳ ಬಾಧೆಯಿಂದ ಮುಕ್ತಿ ದೊರೆಯುತ್ತದೆ ಈ ಮಂತ್ರದಲ್ಲಿ ಕಪಾಲ ಮಾಲಿಕಾಧರ ಅನ್ನುವ ಶಬ್ದ ಬಂದಿದೆ ಕಪಾಲ ಮಾಲಿಕಾಧರ ಎಂದರೆ ಕಪಾಲದ ಮಾಲೆಯನ್ನು ಧರಿಸಿದವರು ಎಂದು ಅರ್ಥ ಕಪಾಲ ಎಂದರೆ ತಲೆಬುರುಡೆ ಕಾಲಭೈರವ ದೇವರು ಕಾಶಿನಗರಿಯ ನಾಥ ಇಂದು ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾ ಭಕ್ತಿಯಿಂದ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಪಾರಾಯಣ ಮಾಡಿ ಪಾರಾಯಣ ಮಾಡಲು ಸಾಧ್ಯವಾಗದಿದ್ದರೆ ಮಂತ್ರವನ್ನು ಶ್ರವಣ ಮಾಡಿ ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ ನಿಮಗೆ ಮೂಲವ್ಯಾಧಿ ಇದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಅಳಲೇಕಾಯಿಯ ಚೂರ್ಣದ ಅರ್ಧ ಚಮಚವನ್ನು ತೆಗೆದುಕೊಂಡು ಅದಕ್ಕೆ ಬೆಲ್ಲದ ಚೂರ್ಣವನ್ನು ಸೇರಿಸಿ ಮತ್ತು ಚೆನ್ನಾಗಿ ಮಿಶ್ರಣವನ್ನು ತಯಾರಿಸಿಕೊಳ್ಳಿ ಈ ಮಿಶ್ರಣವನ್ನು ಪ್ರತಿದಿನ ರಾತ್ರಿ ನಿದ್ದೆ ಮಾಡುವ ಮೊದಲು ಸೇವಿಸಿ ಹೀಗೆ ಮಾಡುವುದರಿಂದ ಮಲಬದ್ಧತೆ ಹಾಗೂ ಮೂಲವ್ಯಾಧಿ ಗುಣಮುಖವಾಗುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಮೊದಲನೇ ಬಾರಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ನಮೋ ಭೈರವ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका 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 कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का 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 काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का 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 काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं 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 का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका का कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका का कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं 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 का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका का कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका का कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका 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 कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का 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 काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ का कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका का कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका का कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका का कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं का काशिका कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिकापुराधिनाथ कालभैरवं भजे अष्टसिद्धिदायकं कपालमालिकाधरं काशिका कालभैरवं भजे